ಓಂ ಅಸ್ಮದ್ಗುರುಭ್ಯೋ ನಮಃ. ಆಪದಾಮಪಹರ್ತಾರಂ ದಾತಾರಂ ಸರ್ವಸಂಪದಾಂ ಲೋಕಾಭಿರಾಮಂ ಶ್ರೀರಾಮಂ ಭೂಯೋ ಭೂಯೋ ನಮಾಮ್ಯಹಂ. ಮನೋಜವಂ ಮಾರುತತುಲ್ಯವೇಗಂ ಜಿತೇಂದ್ರಿಯಂ ಬುದ್ಧಿಮತಾಂ ವರಿಷ್ಠಂ ವಾತಾತ್ಮಜಂ ವಾನರಯೂಥಮುಖ್ಯಂ ಶ್ರೀರಾಮದೂತಂ ಶಿರಸಾ ನಮಾಮಿ. ಜೈ ಶ್ರೀಮನ್ನಾರಾಯಣ. ಶ್ರೀಮದ್ ರಾಮಾಯಣೇ ಸುಂದರಕಾಂಡೇ ಅಥ 31 सर्गः. హనుమత్స్వామి సీతాదేవికి రామచరితమును చెప్పుట. ఏవం బహువిధాం చింతాం చింతయిత్వా మహాకవిః సంస్రవే మధురం వాక్యం వైదేహ్యా వ్యాజహారః. ఏవం బహువిధాం చింతాం చింతయిత్వా మహాకవిః సంస్రవే మధురం వాక్యం వైదేహ్యా వ్యాజహారః. రాజా దశరథో నామ రథకుంజరవాజిమాన్ పుణ్యశీలో మహాకీర్తిః ऋजुराशीर्महायशाः. राजर्षीणां गुणश्रेष्ठः तपसा च ऋषिभिः समः. चक्रवर्तिकुले जातः पुरन्दरसमो बले. अहिंसारधिरक्षुद्रो घृणी सत्यपराक्रमः. मुख्यश्चेक्ष्वाकुवंशस्य लक्ष्मीवान् लक्ष्मीवर्धनः. पार्थिवव्यञ्जनैर्युक्तः पृथुश्रीः पार्थिवर्षभः. पृथिव्यां जरुरन्तायां विस्तृतः सुखदः सुखी. तस्य पुत्रः प्रियो ज्येष्ठः ताराधिपनिभाननः. रामो नाम विशेषज्ञः श्रेष्ठः सर्वधनुष्मतां. रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता. रक्षिता जीवलोकस्य धर्मस्य च परन्तपः. तस्य सत्याभिसन्धश्च वृद्धश्च वचनात् पितुः. सभार्य सहज भ्रात्रा वीरः प्रव्राजितो वनम्. तेन तत्र महारण्ये मृगयां परिधावता. राक्षसा निहता शूरा बहवः कामरूपिणः. जनस्तानवधं श्रुत्वा हतौ च खरदूषणौ. ततस्त्वमर्षापहृता जानकी रावणेन तु. वञ्चयित्वा वने रामं मृगरूपेण मायया. समार्गमानं स्तां देवीं रामः सीतामनिन्दिताम्. आससादवने मित्रं सुग्रीवं नाम वानरम्. ततः स वालिनं हत्वा रामः परपुरञ्जयः. प्रायच्छत् कपिराज्यं तत् सुग्रीवाय महाबलः. सुग्रीवेणापि संदिष्टा हरयः कामरूपिणः. दिक्षु सर्वासु तां देवीं विचिन्वन्ती सहस्रशः. अहं सम्पाति वचना शतयोजनमायतम्. अस्या हेतोर्विशालाक्ष्यां सागरं वेगवान् प्लुतः. यथा रूपं यथा वर्णां यथा लक्ष्मीं च निश्चिताम्. अस्रौषं राघवस्याहं सेयमासाधिता मया. विररामैव मुक्तवासौ वाचं वानरपुङ्गवः. जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता. ततः सा वक्रकेशान्ता सुकेशी केशसंवृतम्. उन्नम्य वदनं भीरुः सिंसुपावृक्षमैक्षता. निशम्य सीता वचनं कपेश्च दिशश्च सर्वाः प्रदिशश्च वीक्ष्य. स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्ति. सातिर्यगोर्ध्वं च तथाप्यतस्ता
निरीक्षमाणा तमचिन्त्य बुद्धिम् दरर्षपिङ्गाधिपतेरमात्यम् वातात्मजम् सूर्यमिवोदयस्तम् सातिर्यगोर्ध्वम् च तथाप्यधस्ताः निरीक्षमाणा तमचिन्त्य बुद्धिम् दरर्षपिङ्गाधिपतेरमात्यम् वातात्मजम् सूर्यमिवोदयस्तम् इतिहासे श्रीमद् रामायणे वाल्मीकिये श्रीमत्सुन्दरकाण्डे 31 सर्गः। आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम्। जय श्रीमन्नारायण।